ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च व्याकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितप्रकरणस्य अपत्याधिकारप्रकरणे भवामः। अवान्तरप्रकरणम् इदं। तस्य प्रकरणस्य एकविंशः पाठः गतपाठः प्रवृत्तः। तस्मिन् एकविंशे पाठे लुक्स्त्रियाम् इति सूत्रे प्रत्युदाहरणविचारः अस्माभिः कश्चन कृतः। तत्र अनाङ्गिरसे अर्थे गम्यमाने तु तत्र वतण्डशब्दात् तत्र ञञ् इति प्रत्ययः भवत्येव। पुनः तत्र ञञन्तात् लोहितादिलक्षणः ष्ठप्रत्ययोऽपि भवति। षित्वात् ङीषि वातण्ड्यायनी इति रूपं भवति इति अस्माभिः पठितं। तत्रैव अणि तु वातण्डी इति प्रयोगः भवति इत्यपि साधितं। ततः परम् अश्वादिभ्यः फञ् इति सूत्रं पठितं। तत्र गोत्रार्थे गम्यमाने पठितेभ्यः शब्देभ्यः तत्र फञ् इति प्रत्ययः भवति गोत्रापत्यार्थे। आश्वायनः इत्यादीनि रूपाणि साधितानि। ततः गणसूत्रं पठितं पुंसि जाते इति। जातस्य गोत्रापत्यं जातायनः इति पठितं। पुंसि एव सः प्रयोगः। जातायाः अपत्यम् इत्यस्मिन् अर्थे तु जातेयः इति प्रयोगः भवति इति पठितं। ततः परं सूत्रं पठितं भर्गात्रयीकर्ते इति। गोत्रापत्यार्थे गम्यमाने त्रयीकर्तार्थे भर्गशब्दात् फञ् प्रत्ययः भार्गायणः इति प्रयोगः साधितः। त्रयीकर्तः यः सः भार्गायणः इत्यर्थः। भार्गिः तु अन्यः। यत्र त्रयीकर्तार्थो न विवक्षितः तत्र भार्गिः इति प्रयोगो भवति इत्यर्थः। तदनन्तरं सूत्रम् अस्माभिः पठितं शिवादिभ्योऽण् इति। शिवादिगणपठिताः शब्दाः अपि अस्माभिः श्रुताः, तेषां दर्शनं कृतम्। अपि च तत्र अणप्रत्ययविधानपूर्वकं तत्र विशिष्टा व्यवस्था कृता। ततः तत्र त्रिविधं रूपं गङ्गाशब्दस्य दृष्टं। गाङ्गः, गाङ्गायनिः, पुनः गाङ्गेयः एवं रीत्या। शिवादिगणे पठितस्य शब्दस्य आद्यमुदाहरणं तु शिवस्य अपत्यं शैवः इति दृष्टं। ततः अवृद्धाभ्यो नदीमानुषीभ्यस्तन्नामिकाभ्यः इति सूत्रम् अस्माभिः पठितं। तत्र सूत्रे विद्यमानानि यानि उदाहरणानि तेषां चिन्तनं रूपसिद्धिः च कृता। यामुनः, नार्मदः इति। ततः मानुषीवाचकेभ्यः शब्देभ्यः चिन्तितायाः अपत्यं चैन्तितः इति। अवृद्धाभ्यः किम् इति प्रत्युदाहरणं दृष्टं। वृद्धसंज्ञकात् तु न भवति एषः तत्र अणप्रत्ययः, अपि तु तत्र ढकप्रत्ययः एव भवति वासवदत्तेयः इति प्रयोगे। ततः नदीवाचकः यः शब्दः नास्ति, अपि च मानुषीवाचकश्च यः शब्दः नास्ति, ततः तु तत्र ढक एव भवति। अतः विनतायाः अपत्यं वैनतेयः। ततः परं च तत्र तन्नामिकाभ्यः इति किम् इति चेत् शोभनायाः अपत्यं शौभनेयः इत्येव भवति। शौभनः इति तु न भवति इति एतावत्पर्यन्तम् अस्माभिः तत्र गतसूत्रे पठितम्। एवञ्च एकविंशः पाठः गतपाठः आसीत्। इदानीं तत्र द्वाविंशस्य पाठस्य भवति तत्र आरम्भः। द्वाविंशे पाठे अत्र अस्माभिः सर्वादौ तत्र सूत्रं पठ्यते।
ऋष्यन्दकवृष्णकुरुभ्यश्च इति। अष्टाध्याय्यां साक्षात् अग्रिममेव सूत्रं भवति, अवृद्धाभ्यो नदीमानुषि इत्यादि सूत्रानन्तरं सूत्रस्य पदच्छेदः द्रष्टव्यः। तत्र ऋष्यन्दकवृष्णिकुरुभ्यः इति प्रथमं पदं वर्तते, पञ्चमी विभक्तेः बहुवचनान्तम् इदं पदं भवति। ततः च इति अव्ययं पठ्यते। ततः तत्र समासः अस्माभिः ज्ञातव्यः। ऋषिश्च, अन्धकश्च, वृष्णिश्च, कुरुश्च, ऋष्यन्दकवृष्णिकुरवः तेभ्यः ऋष्यन्धकवृष्णिकुरुभ्यः इति इतरेतरयोगद्वन्द्वसमासो अत्र भवति। द्वन्द्वसमस्तपदात् अत्र पञ्चमी विभक्तेः बहुवचनं भवति इत्युक्तमेव। च इति अव्ययपदं भवति। अत्र अण् इति अनुवर्तते शिवादिभ्योऽण् इति इत्यस्मात्। ततः तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते अधिकाराः अपि अत्र लभ्यन्ते। अतः तत्र व्याख्याता किं कथयति तद् द्रष्टव्यम्। यद्यपि मूले ऋषयो मन्त्रद्रष्टारः नाम ऋषिशब्दस्य निर्वचनं कृतमस्ति, तथापि तत्र ऋषिशब्दविषये विशेषेण कथयन् अस्ति कः व्याख्याता तद्द्रष्टव्यम्। अतः व्याख्यानमनुसरन्तु अतीव महत्त्वपूर्णः विषयः व्याख्यात्रा उच्यमानः वर्तते। किं कथयति? प्रलीनाः वेदाः तपोबलवशात् यान् अर्षन्ति प्राप्नुवन्ति ते ऋषयः इति। नाम ये वेदाः वर्तन्ते, प्रलीनाः ये वेदाः वर्तन्ते, ते वेदाः तपोबलवशात् यान् अर्षन्ति, एवं खलु? नाम ये प्रलीनाः वेदाः वर्तन्ते तान् वेदान् ये तपोबलात् अर्षन्ति, अर्षन्ति अर्थात् प्राप्नुवन्ति, ते ऋषयः भवन्ति। अवगम्यते वा न वा? नाम ऋषयः के इत्युच्यते अत्र, तस्य व्युत्पत्तिः उच्यते। नाम ये प्रलीनाः वेदाः वर्तन्ते, एवं खलु? प्रलीनाः नाम ब्रह्मरूपाः, ईश्वररूपाः ये वेदाः वर्तन्ते। नाम वस्तुतः ईश्वरस्य एव नामान्तरं वेदः, शब्दरूपेण अस्माकं कृते सः लब्धः। ईश्वराख्यं यज्ञानं, यतः ईश्वरः ज्ञानस्वरूपं, तज्ज्ञानस्वरूपं ब्रह्म अथवा ईश्वरः यः सर्वव्यापकः वर्तते, सः शब्दब्रह्मरूपेण अस्माकं कृते श्रुतिपरम्परया लब्धः वर्तते। अतः वस्तुतः सः लीनावस्थायां भवति, तत्रापि प्रकृष्टतया लीनावस्थायां भवति। कः? ईश्वरः सर्वत्र लीनः, सर्वत्र व्यापकः, सर्वत्र यस्य उपस्थितिः भवति। अतः तादृशाः प्रलीनाः ये वेदाः वर्तन्ते, तपोबलवशात् यान् अर्षन्ति, तादृशान् वेदान् ये अर्षन्ति अर्थात् प्राप्नुवन्ति, ते ऋषयः भवन्ति, एवं खलु? तथा च तैत्तिरीये इति अग्रे कथयति। नाम तैत्तिरीये श्रुतं, किं श्रुतं? नाम ऋषयः नाम के इत्युच्यते तैत्तिरीयग्रन्थे, तैत्तिरीय आरण्यकादिषु अथवा तैत्तिरीयसंहितादिषु ऋषिशब्दनिर्वचनं क्रियते। किं कथ्यते? अजान् ह वै प्रश्नेस्तपस्यमानान् ब्रह्म स्वयंभवभ्यानर्षत् त ऋषयो अभूवन्।
तदृषीणां ऋषित्वम् इति तस्य व्याख्यानम् अग्रे करोति व्याख्याता। नाम तैत्तिरीयस्य पङ्क्तिः एषा, या अजान् ह वै पृश्नींस्तपस्यमानान् ब्रह्म इत्यादि या पङ्क्तिः पठिता अधुनैव, तस्याः पङ्क्तेः व्याख्यानं करोति। किं कथयति? अजाः नित्याः न जायन्ते इति अजाः के ते? वेदाः। अर्थात् वेदो नाम ईश्वरः। अर्थात् सः तु अनादिनिधनरूपः, यस्य आदिर्नास्ति निधनं नास्ति, एवं खलु। यश्च सर्वत्र आद्यन्तरहितः सन् सर्वव्यापकः। अतः अजाः नाम नित्याः। अग्रे कथयति पृश्नयः अर्थात् शुक्लाः। शुक्लशब्देन अत्र नाम तेषां वेदानां शुक्लः वर्णः इति न, शुक्लाः नाम शुद्धाः। नाम अशुद्धतायाः यत्र सुतराम् अवसरलेशोऽपि न वर्तते, एवं खलु। तादृशाः शुद्धाः इति यावत् नाम एतादृशः अर्थः अजाः इत्यस्य, पृश्नयः इत्यस्य च। अग्रे किमुक्तं तत्र? तान् तपस्यमानान् इति, नाम उपरि उक्तं खलु तपस्यमानान् ब्रह्म, नाम तान् तपस्यमानान्, तपश्चरतः, तपस्यमानान् अर्थात् तपश्चरतः, स्वयंभूकः अनादि, तत् किं? ब्रह्म स्वयं भवति, यः सः स्वयंभू, यत्तत् स्वयंभू कः? किं? तद् ब्रह्म। ईश्वरश्चेत् स्वयंभूः इति दीर्घ ऊकारान्तः अपि शब्दः तत्र भवितुम् अर्हति, एवं खलु। ब्रह्म वेदः नाम क्रमशः कथयन् अस्ति। ब्रह्म अर्थात् वेदः अभ्यानर्षत् इति। अभ्यानर्षत् नाम प्राप्नुवन् इति, प्राप्तवन्तः ये। ते के? ते ऋषयः। नाम योगबलेन तपश्चर्यया ज्ञानरूपम् ईश्वरं स्वकीये अन्तःकरणे ये अवधारितवन्तः, नाम ज्ञानरूपम् ईश्वरं साक्षात् कृतवन्तः। मन्त्ररूपम् ईश्वरं, मन्त्ररूपः कः? वेदः। वेदः कः? ईश्वरः। मन्त्ररूपम् ईश्वरं ये स्वीये अन्तःकरणे दृष्टवन्तः, अत एव ते द्रष्टारः। ऋषयो मन्त्रद्रष्टारः इति खलु उच्यते। स एव अभिप्रायः अत्र उच्यमानः वर्तते। अतः अग्रे कथयति ऋषगतौ इति धातोः तत्र एषः शब्दः ऋषिः इति सम्पद्यते। आभिमुख्येन प्राप्नोत् इति, नाम अभ्यानर्षत् इत्यत्र ऋषगतौ इति धातुः वर्तते इत्यर्थः। नाम आभिमुख्येन प्राप्नोत् इति कः? यः सः ऋषिः इत्यर्थः। अग्रे कथयति ते वेदस्य अर्षणात्, अर्षणात् नाम प्राप्तिद्वारा अथवा प्राप्तेः ऋषिशब्दवाच्याः अभवन् इति वेदभाष्यम्। अतः वेदस्य अर्षणं नाम प्राप्तिं कृतवन्तः इति कृत्वा ते ऋषिशब्दवाच्याः सञ्जाताः इति वेदभाष्ये भाष्यकारैः तत्र ऋषिशब्दस्य निर्वचनं क्रियते इति। कस्मिन् वेदभाष्ये इति तु द्रष्टव्यम्। सायणेन रचिते भाष्ये वा अथवा अन्येन भाष्यकारेण क्वचित् इत्थं व्युत्पादनं कृतं वा, परन्तु इदं व्युत्पादनं युज्यते, एवं किल। अग्रे कथयति सर्गादिसमये वेदान् सेतिहासान् महर्षयः, एवं खलु। अत्र मध्ये सन्धिकार्यमस्ति, तुगागमः मध्ये जातः वर्तते। सर्गादिसमये वेदान् सेतिहासान् महर्षयः लेभिरे तपसा पूर्वम् अनुज्ञाताः स्वयंभुवा इति। नाम सर्गादिसमये नाम तदेव सृष्टेः आरम्भकाले इमान् वेदान् इतिहाससहितान् लेभिरे अर्थात् प्राप्तवन्तः के? महर्षयः। कथं? तपसा पूर्वम् अनुज्ञाताः स्वयंभुवाः, नाम स्वयं ईश्वरेण ते अनुज्ञाताः, नाम ते स्वयं एतत् कर्मणि प्रवर्तिताः अथवा स्वयं तेन ऋषिणा ये ऋषयः ईश्वरेण ये ऋषयः उत्पादिताः तेषाम् अन्तःकरणे
जगतः कल्याणाय जगतः क्षेमाय ज्ञानरूपस्य प्रकाशः शब्दरूपेण कृतः। तैश्च ऋषिभिः सः ज्ञानरूपः शब्दः श्रुतिपरम्परया तच्छिष्यैः एवं रीत्या क्रमशः तत्र कश्चन क्रमः प्रवृत्तः। अतः एतावत्पर्यन्तम् अस्माकं कृते ज्ञानराशिरूपः वेदः अद्यावधि अपि अस्मिन् काले अपि सुरक्षतया प्राप्यते इति पुराणेषु प्रसिद्धं। नाम एषा कारिका पुराणकारिका काचित् प्रदत्ता। तत्र विविधेषु पुराणेषु एवं रीत्या अपि तत्र ऋषीणां स्वरूपम् इत्थं कथितं वर्तते इति। अग्रे कथयति कात्यायनप्रणीतसर्वानुक्रमणिकाख्यग्रन्थे स्पष्टमेतत् इति। कात्यायनऋषिणा तत्र प्रणीतः कश्चन ग्रन्थः। कः ग्रन्थः? सर्वानुक्रमणिका इति कश्चन ग्रन्थः। तस्मिन् ग्रन्थे एतद्विवरणं कात्यायनेन ऋषिणा तत्र विवृतं वर्तते। एवं खलु। किञ्च पुराणशब्दविषये अपि तत्र ब्राह्मणानाम् आरण्यकग्रन्थानाञ्च एव नामान्तरं पुराणम् इति भवति इत्यपि केचन प्रतिपादयन्ति। अत्याधुनिकास्तु तत्र ब्रह्मवैवर्तभागवत इत्यादीनि पुराणानि अपि वर्तन्ते। तान्यपि पुराणकोटौ कैश्चित् प्रवेशितानि वर्तन्ते इत्यपि किञ्चन मतं वर्तते। भवतु, सः विषयः कश्चन भिन्नः। वयं तु अत्र ऋष्यन्धकवृष्णिकुरुभ्यश्च इति सूत्रव्याजेन तस्मिन् सूत्रे आगतं ऋषिपदम् आदाय को नाम ऋषिः इति तत्र विचारं पुरस्कृत्य व्याख्यातुः अनुसारम् अत्र अवगच्छन्तः स्मः, पश्यन्तः स्मः। अग्रे कथयति तदाह नाम एतावन्तम् आशयं मनसि कृत्य मूले कथयति। किं कथयति? ऋषयो मन्त्रद्रष्टार इति। मन्त्राणां द्रष्टारः सन्ति ये ते भवन्ति ऋषयः इति। अतः तत्र सूत्रार्थः ज्ञातव्यः। आदौ ऋषिशब्दविषये निर्वचनं कृतम्। अग्रे व्याख्याता किं कथयति? अग्रिमशब्दः कः दृश्यते तत्र सूत्रे इति चेत् अन्धक इति शब्दः दृश्यते। अतः अग्रे कथयति अन्धकशब्देन वृषणिशब्देन कुरुशब्देन च अन्धकादिवंश्याः विवक्षिताः। नाम अग्रे अन्धकशब्दः यः पठितः तेन अन्धकवंश्याः ग्राह्याः। वृषणिशब्दः यः सूत्रे गृहीतः तेन वृषणिवंशः ग्राह्यः। एवमेव कुरुशब्दः यः पठितः तेन कुरुवंशाः अत्र ग्राह्यः अथवा ते तत्तद्वंश्याः अत्र विवक्षिताः वर्तन्ते इत्यर्थः। एवञ्च आहत्य सूत्रस्य अर्थः कः भवति तमर्थम् अग्रिमया पङ्क्त्या कथयति व्याख्याता। पश्यन्तु, ऋषिविशेषवाचिभ्यः नाम ऋषिवाचकाः सन्ति ये शब्दाः तेभ्यः अन्धकादिवंशवाचिभ्यश्च नाम अन्धकवंश्याः वृषणिवंश्याः कुरुवंश्याश्च ये वर्तन्ते तद्वाचकाः ये शब्दाः वर्तन्ते तेभ्यः शब्देभ्यः च अपत्ये नाम अपत्यार्थे गम्यमाने अण् स्यादित्यर्थः। नाम अण् इति प्रत्ययो भवति इति अर्थः उच्यते। कुतः अयम् अणारभ्यते इति चेत् उच्यते ज्ञोपवादः व्याख्यात्रा उच्यते। यतः सामान्येन पूर्वम् अत इति अथवा बाफादिभ्यश्च इत्यादिभिः सूत्रैः तत्र अदन्तादिभिः प्रकृतिभिः सामान्येन इञ विहितः दक्षस्य अपत्यं पुमान् दाक्षिः इति। परन्तु येभ्यस्तु इञ नापेक्षितः अपत्यार्थे इति कृत्वा प्रकृते इञः अयम् अपवादः आरभ्य अत्र कृतः वर्तते अणुविधानेन इति। कथयति अग्रे
ऋषिभ्य उदाहरति नाम ऋषिवाचकेभ्यः अपत्यार्थे अणम् उदाहरति अणः उदाहरणम् अत्र प्रस्तौति इत्यर्थः। किमुदाहरणं दत्तं? वासिष्ठः इति। तर्हि कथं विग्रहः कर्तव्यः? वसिष्ठस्य अपत्यं पुमान् वासिष्ठः इति। एवं खलु? तत्र तदेव वसिष्ठशब्दात् अदन्तत्वात् इयं प्राप्तः, परन्तु तम् इयं प्रबाध्य अणेव, अतः वसिष्ठ अण आदिवृद्धिः वासिष्ठ अ भत्वात् अलोपः वासिष्ठ अ वासिष्ठ सूसस्य ऋत्विसर्गे सति वासिष्ठः इति सिद्ध्यति प्रयोगः। एवमेव ऋषिवाचकात् अन्यः प्रयोगः साध्यते, वैश्वामित्रः। तत्र विश्वामित्रशब्दात् अपत्यार्थे अणप्रत्ययः आदिवृद्धिः वैश्वामित्र अ भत्वात् अलोपः वैश्वामित्र इति शब्दः सिद्धः भवति, सुप्रत्ययः सस्य ऋत्विसर्गे सति वैश्वामित्रः इति सिद्ध्यति प्रयोगः। ऋषिवाचकेभ्यः इदम् उदाहरणं सम्पन्नम्। इदानीं तत्र अन्धकवाचकेभ्यः नाम अन्धकवंश्यवाचकेभ्यः शब्देभ्यः तत्र उदाहरणानि अग्रे वक्ष्यन्ते। तत्र कथयति अन्धकेभ्यः नाम कः अर्थः? अन्धकवंशवाचिभ्यः उदाह्रियते इत्यर्थः। यद् मूले उक्तं तस्य किमुच्यते? किमुदाहरणं प्रदत्तं? श्वाफल्क इति। एवञ्च तत्र श्वाफल्कः इति रूपं साधनीयं। तत्र उच्यते श्वफल्कस्य अपत्यम् इति विग्रहः। श्वफल्कः कश्चन वृष्णिपुत्रविशेषः, स च ऋषिः, अतः ऋषेः अपत्यम् इत्यस्मिन् विषये तत्र अयं प्रत्ययः भवति। श्वफल्क इत्यस्मात् शब्दात् अण आदिवृद्धिः श्वाफल्क अकारस्य लोपः श्वाफल्क श्वाफल्क सुप्रत्ययः सस्य ऋत्विसर्गे सति श्वाफल्कः इति सिद्ध्यति तत्र प्रयोगः। एवं खलु? ततः एषः अन्धकवंश्यः इति कृत्वा कश्चन विशिष्टः कश्चन विशेषः अत्र उक्तः। एवं खलु? अग्रे वृषणिभ्यः इत्युच्यते। नाम मूले उक्तं खलु वृषणिभ्यः, तत्र उच्यते वृषणिवंश्यवाचिभ्यः उदाह्रियते इत्यर्थः। तर्हि तत्र वृषणिवंश्यः कः? वसुदेवः आसीत् खलु? तत्र उच्यते वसुदेवस्य अपत्यं पुमान् वासुदेवः। शब्दः कः साधनीयः? वासुदेवः इति। श्रीकृष्णस्य नामान्तरं किल वासुदेवः इति। यतः तस्य वंशः कः? वृष्णिवंशः। वृष्णिवंशे एव कश्चन सञ्जातः वसुदेवः। तस्य वसुदेवस्य अपत्यं पुमान् भवति वासुदेवः। तर्हि वसुदेवशब्दात् तत्र अणप्रत्ययः णित्वात् आदिवृद्धिः वसुदेव वासुदेव भत्वात् वासुदेव इत्यत्र वकारोत्तरवर्तीयः अकारः तस्य लुक् भवति, तस्य लोपः भवति। अतः वासुदेव वासुदेव विशिष्टत्वात् सुप्रत्ययः सस्य ऋत्विसर्गे सति वासुदेवः इति प्रयोगः तत्र सिद्धः भवति। समीचीनं। तत्र वृष्णिवंशस्य एव उदाहरणान्तरम् एकम् इतोपि प्रस्तौति। तत् किम् इति चेत् अनिरुद्धः। तस्य विग्रहः कथम्? अनिरुद्धस्य अपत्यम् इति विग्रहः इति। वृष्णिवंशे एव अनिरुद्धः कश्चन संजातः। कृष्णस्य पुत्रः प्रद्युम्नः, प्रद्युम्नस्यापि पुत्रः अनिरुद्धः। अतः समानवंशः इति कृत्वा तत्र वृष्णिवंशः एतेषाम्। अतः अनिरुद्धस्य अपत्यं पुमान् इत्यस्मिन् अर्थे अदन्तत्वात् तत्र इञ प्राप्तः, परन्तु सः नापेक्षितः इति कृत्वा ऋष्यन्धकवृष्णिकृभ्यश्च इत्यनेन सूत्रेण अण इत्येव भवति। अतः तत्र अनिरुद्धशब्दात् अणि सति आदिवृद्धौ
आनिरुद्धः इति प्रयोगः भवति। अतः अनिरुद्धस्य अपत्यम् आनिरुद्धः इति वक्तुं शक्यते। समीचीनम्। एवं तर्हि तत्र वृषणिवंशीयानां कश्चन तत्र उदाहरणद्वयं प्रदत्तम्। इदानीम् अग्रे कश्चन विचारः वृषणिवंशसम्बन्धः एव उच्यमानः वर्तते। तत्र कथयति व्याख्यायां किं तत् पश्यन्तु। ननु शूरो नाम कश्चित् वृषणिवंश्यः। वृषणिवंशे एव कश्चन जनः सञ्जातः, तस्य नाम शूरः इति। एवं खलु। तस्यापत्यं शौरिः इति कथम्? एवं खलु। शूरस्य अपत्यं शौरिः इति, परन्तु न स्यात् खलु। कुतः? अग्रे उच्यते अणप्रसङ्गात् इति। नाम वृषणिवंशवाचिभ्यस्तु अण खलु विहितः, यथा वासुदेवः, अनिरुद्धः इत्यादि। तर्हि प्रकृते अपि शूरशब्दात् इञ कथम्, अण कुतो न? शौरिः इति निर्मीयते, शौरः इति कुतो नोच्यते इत्यतः आह किमाह शौरिरिति मूले पश्यन्तु। शौरिः इति तु बाह्वादित्वात् इञ इति भवति इति कथयति। बाह्वादित्वात् इत्यनन्तरम् इञासमाधेयम् इति शेषः। नाम मूले तत्र शौरिः इति तु बाह्वादित्वात्, एतदनन्तरम् इञासमाधेयम् इति वक्तव्यं। नाम शौरिः इति तु बाह्वादित्वात् इञासमाधेयं, नाम शौरिः इति रूपम् इञ इति प्रत्ययद्वारा समाधेयं। तर्हि तत्र शूरशब्दः बाह्वादिगणे पठितः इति कृत्वा तस्मात् इञ इति प्रत्ययः तत्र शूरशब्दस्य गणेपाठसामर्थ्यात् विधेयः। अतः सति वृषणिवंशवाचकत्वे अपि शूरशब्दात् अणप्रत्ययं कर्तुं न शक्नुमः। स्यान्नाम सः वृषणिवंश्यः, परन्तु बाह्वादिगणे तस्य पाठस्य विशेषेण, बाह्वादिगणे तस्य शब्दस्य विशेषेण पाठः कृतः इति कृत्वा तत्र शौरिः इत्येव प्रयोगः विधेयः। ङित्वादादिवृद्धिः भवति, अन्यानि कार्याणि तत्र अस्माभिः ज्ञायन्ते एव, अतः शौरिः इति रूपं सिद्धं भवति। समीचीनम्। इति एतावता वृषणिवंशवाचकेभ्यः अणः उदाहरणं तत्र उक्तं ग्रन्थकारेण। इदानीम् एकः वंशविशेषः तत्र अवशिष्टः अस्ति, कुरु इति अन्ते। नाम कुरुः इति ऋष्यन्दकवृषणि कुरुभ्यश्च इत्युक्तं खलु। अतः कुरुभ्य इति कथयति मूले। कुरुवंशवाचिभ्य उदाह्रियते इत्यर्थः। नाम कुरुवंशवाचकाः ये सन्ति तद्वाचकेभ्यः शब्देभ्यः अत्र उदाह्रियते, नाम उदाहरणं प्रस्तूयते इत्यर्थः। कथयति व्याख्यातः नकुलसहदेवौ प्रसिद्धौ। कुरुवंश्यौ एकः नकुलः, अपरश्च सहदेवः। एवमेव अन्येपि सन्ति एव खलु। युधिष्ठिरः, तस्य अपि च अर्जुनः, भीमः, नकुलः, सहदेवः इत्येवं रीत्या। पुनः एतेपि सर्वेपि खलु। कः? धृतराष्ट्रः, दुर्योधनः, अपि च एते स्वयं पाण्डुः। एते सर्वेपि कुरुवंशेषु प्रसिद्धाः खलु। परन्तु अत्र तेषु विद्यमानेषु द्वयोः एव ग्रहणं कृतं। नाम नकुलसहदेवौ प्रसिद्धौ इति। तत्र नकुलशब्दात् अपत्यार्थे ऋष्यन्दकवृषणिकुरुभ्यश्च इत्यनेन अणप्रत्ययः। अतः नकुल अण आदिवृद्धिः, नाकुल अ भत्वात् अलोपः, नाकुल अ मेलनेन नाकुल इति रूपं सिद्ध्यति। ततः सुप्रत्ययः सस्यरुत्तविसर्गे सति नाकुलः इति लभ्यते। एवमेव सहदेवः इत्यपि खलु आसीत्। अतः सहदेवस्य अपत्यं पुमान् साहदेवः इति रूपं सिद्ध्यति। एवमेव
युधिष्ठिरस्य अपत्यं पुमान् यौधिष्ठिरः, भीमस्य अपत्यं पुमान् भीमः, अर्जुनस्य अपत्यं पुमान् अर्जुनः, धृतराष्ट्रस्य अपत्यं पुमान् धार्तराष्ट्रः, एवं खलु। पाण्डोः अपत्यं पुमान् पाण्डवः, एवं रीत्या सर्वत्र ऋष्यन्दकवृषणकुरुभ्यश्च, एवं रीत्या तत्र व्यवस्था ज्ञेया। समीचीनम्। अग्रे अस्ति कश्चन विशेषः अत्र उच्यमानः। किं कथितत् पश्यन्तु। ननु अत्रेः अपत्यम् इत्यर्थे अत्रिः कश्चन ऋषिवाचकः शब्दः किल। अत्रेः अपत्यम् इत्यर्थे कथयति इतश्चानीयः इति ढकि आत्रेयः इति कथम्। अत्रेः अपत्यं पुमान् किं रूपं भवति, आत्रेयः इति रूपं भवति। अत्रि च ऋषिवाचकः। अत्रिशब्दात् अणि सति आदिवृद्धौ क्षन्तव्य ढकि सति आदिवृद्धौ ढस्य ए आदेशे सति इकारलोपे सति आतृ एया आत्रेय सुप्रत्ययः सस्य रुत्विसर्गे सति आत्रेयः इति प्रयोगः भवति सिद्धः। समीचीनम्। तर्हि तत्र उच्यते नाम अयं प्रयोगः कथम् इति। तत्र एषा आपत्ति कुतः उत्पाद्यते चेत् अग्रे उच्यते ऋष्यण इञः इव ढकोऽपि बाधौ चित्यात्। यथा ऋष्यण नाम ऋष्यन्दकवृषणकुरुभ्यश्च इत्यनेन विहितेन अण इञः बाधः क्रियते, तद्वत् ढकोऽपि बाधः कुतो न, एवं वा न वा। ढकः अपि बाधः भवितुम् अर्हति विशेषविधानसामर्थ्यात्। अतः ढकः बाधे सति पुनः अणेव स्यात्, तर्हि अण यदि प्रवृत्तः, ढकं प्रबाध्य यदि अण प्रवृत्तः, तर्हि आत्रेयः इति प्रयोगः भवितुं नार्हति, अपि तु आत्रः इति अनिष्टः प्रयोगः लप्स्यते। प्रयोगस्तु आत्रेयः इत्येव अपेक्षितः इति, एवं खलु। तर्हि एतादृश शङ्कायां जातायां तत्र समाधीयते इञ एवेति। मूले पश्यन्तु, इञः एव अयम् अपवादः, न तु ढकः। न तु ढकः इति नोक्तं मूले, तद् अहं कथयन्नस्मि स्पष्टतार्थम्। एवं खलु। इञः एव अयम् अपवादः मध्येपवादन्यायात् इति काचित् परिभाषा अस्माभिः असकृतप्रसङ्गेषु प्राक्तनप्रकरणेषु सा परिभाषा श्रुता वर्तते। तत्र उच्यते न्यायः एवं वर्तते, मध्ये अपवादाः पूर्वान् विधीन् बाधन्ते न तूत्तरान् इति। मध्ये यदि अपवादः स्थितः वर्तते, सः अपवादः पूर्वानेव विधीन् बाधते, न तु उत्तरान् विधीन् बाधते। तर्हि अत्र ज्ञातव्यं मध्ये स्थितः अपवादः कः, कश्च सः पूर्वः विधिः यस्य बाधस्तेन क्रियते, कश्च सः उत्तरतः विद्यमानः विधिः यं बाधम् एतन्न्यायबलात् सः अपवादः बाधितुं न शक्नोति इति चेत् अत इञ इति अपि च बाफादिभ्यश्च इत्यादि चतुर्थाध्यायस्य 95तमं सूत्रं भवति। अत इञ अपवादः यः वर्तते, येन बाधः क्रियते, सः कः, सः ऋष्यन्धकवृषणकुरुभ्यश्च इति वर्तते। तत्क्व इति चेत् 1400-तमं तत्सूत्रम्। अतः तेन तस्य बाधः क्रियते, नाम मध्ये अपवादः सः। परन्तु ढक् विधानं क्व इति चेत् स्त्रीभ्यो ढक्, अपि च तस्मिन् एव क्रमे द्व्यचः इतश्चानीयः। इतश्चानीयः इत्यनेन खलु इकारान्तात् ढक् प्रत्ययः विहितः अत्रीति शब्दात्। तत्र ढक् स्त्रीभ्यो ढक् इत्यस्मात् अनुवर्तते। तच्च क्व, तत्तस्मिन्नेव पादे 22-तमं सूत्रं वर्तते। एषः विचारः स्फुटतया अवगन्तव्यः यदि, तर्हि भवतां पुरतः अष्टाध्यायी अपेक्षिता।
एवं किल। अतः तत्र पश्यन्तु, ऋष्यन्दकवृष्णिगुरुभ्यश्च इति अपवादः मध्ये स्थितः वर्तते। इयविधायकम् अत इय इत्यादीनि शास्त्राणि पूर्वं वर्तन्ते। अतः मध्ये अपवादाः, अर्थात् मध्ये स्थितः ऋष्यन्दकवृष्णिगुरुभ्यश्च इति अपवादः पूर्वं विद्यमानम् अत इय इति विधिमेव बाधितुं समर्थः, न तु इतश्चानीयः इति उत्तरतः वर्तते यः विधिः, तं विधिं तु बाधितुं न समर्थः। कुतः? परिभाषाबलात्। परिभाषा का? मध्ये अपवादाः पूर्वान् विधीन् बाधन्ते न तु उत्तरान् इति नियमनम्, इति परिभाषा। एवं किल। एवञ्च तस्य फलं किम्? अत्रेः अपत्यम् इत्यस्मिन् अर्थे सति अर्थस्य सति अत्रेः ऋषिवाचकत्वात् अपि सति नाम अत्रिशब्दस्य ऋषिवाचकत्वे सत्यपि तत्र ऋष्यन्दकवृष्णिगुरुभ्यश्च इत्यनेन सूत्रेण अण इति प्रत्ययो न भवति, अपि तु तत्र तस्य इकारान्तत्वात् इतश्चानीयः इत्यनेन सूत्रेण ढगेव भवति। अतः ढकि सति तस्य ए आदेशे सति आत्रेयः, अत्रेः अपत्यं पुमान् आत्रेयः इत्येव प्रयोगो भवति इति अस्माभिः ज्ञातव्यम्। समीचीनम्। एवञ्च आत्रेयः इति सिद्धम् इति एतावानेव च विशेषः अस्मिन् सूत्रे वर्तते। मूले उक्तं खलु अत्रिशब्दात् तु परत्वात् ढक् आत्रेयः, एतावान् विशेषः अत्र भवति सिद्धः। समीचीनम्। इदानीम् अस्माभिः तत्र अग्रिमं सूत्रम् अस्ति प्रवेष्टव्यम्। अष्टाध्याय्यान् तावत् यथा ऋष्यन्दक इत्यादिसूत्रानन्तरं सूत्रं वर्तते तथैव स एव क्रमः अत्रापि आश्रितः वर्तते कौमुद्याम्। तच्च सूत्रं मातृतसङ्ख्यासम्भद्रपूर्वायाः इति भवति। सर्वादौ सूत्रस्य पदच्छेदः द्रष्टव्यः। सूत्रे आहत्य त्रीणि पदानि वर्तन्ते। प्रथमं पदं तावत् मातुः इति। तद् मातृ इति ऋकारान्तस्य शब्दस्य षष्ठीविभक्तेः एकवचनान्तं पदं भवति। मातुः जानीमः वयं। शब्दाधिकारे तावत् ऋकारान्तानां शब्दानां विस्तरेण व्यवस्था अस्माभिः ज्ञाता वर्तते। सूत्रे द्वितीयं पदं भवति उत् इति। उत् इति तकारान्तशब्दस्तत्र पदं तु उत् इति सम्पद्यते। तृतीयं पदं भवति सङ्ख्यासम्भद्रपूर्वायाः इति। षष्ठीविभक्तेः एकवचनान्तं भवति। अस्य पदस्य विग्रहः कथं कर्तव्यः इति चेत् सङ्ख्या च सं च, सम् इति प्रादिषु पठ्यते खलु, सः सम्, अग्रे भद्रश्च, सङ्ख्यासम्भद्राः क्षन्तव्यः, सत्यं वक्तुं शक्यते। सङ्ख्यासम्भद्राः पूर्वाः यस्याः सा सङ्ख्यासम्भद्रपूर्वा इति। तस्याः सङ्ख्यासम्भद्रपूर्वायाः इति। प्रकृते द्वन्द्वगर्भः बहुव्रीहिः भवति। नाम तादृशः बहुव्रीहिः अस्मिन् पदे वर्तते यस्य बहुव्रीहेः अपि अन्तः द्वन्द्वः वर्तते, यस्य बहुव्रीहेः अपि अन्तः गर्भे द्वन्द्वः वर्तते इत्यर्थः। एवञ्च विग्रहः अपि अस्माभिः ज्ञातः। समीचीनम्। नाम मातृशब्दः कीदृशः अपेक्षितः? यस्मात् पूर्वं सङ्ख्यावाचकः कश्चन शब्दः स्यात्, अथवा सम् इति प्रादिः स्यात्,
अथवा भद्र इति शब्दः स्यात्। प्रकृते शिवादिभ्यो इत्यस्मात् सूत्रात् अण् इत्यनुवर्तते। तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्येते अधिकाराः अपि अत्र लभ्यन्ते। समीचीनं। किं कथयति व्याख्याता तं पश्यामः। सः तु साक्षात् उदाहरणे प्रविशन्नस्ति। अतः मूले ग्रन्थकारेण यः सूत्रार्थः उक्तः सः सूत्रार्थः एकवारं द्रष्टव्यः। किं कथयति पश्यन्तु। सङ्ख्यादिपूर्वस्य आदिशब्देन तत्र सम् अपि भद्र अपि इत्यनयोः शब्दयोः अपि ग्रहणं कार्यम्। एवं किल। तर्हि सङ्ख्यादिपूर्वस्य मातृशब्दस्य उदादेशः स्यात् अणप्रत्ययश्च इत्युच्यते। सङ्ख्यादिपूर्वस्य नाम मातृशब्दः कीदृशः, यस्मात् पूर्वं नाम यस्य पूर्वपदत्वेन सङ्ख्यावाचकः शब्दः स्यात् अथवा सम् इति उपसर्गः सम् इति प्रादिः पूर्वपदत्वेन स्यात् अथवा भद्र इति पूर्वपदत्वेन स्यात्। तादृशात् मातृशब्दात् तत्पूर्वात् मातृशब्दात् अणप्रत्ययो भवति इति। एवं तर्हि सङ्ख्यापूर्वायाः तत्र मातुः नाम मातृशब्दात् उदाहरणद्वयं प्रस्तूयते। द्वैमातुरः षाण्मातुरः। एतदुदाहरणद्वयम् अस्माभिः तद्धितार्थोत्तरपदसमाहारे च इति समासेषु तत्सूत्रपठनवेलायामपि विस्तरेण साधितं वर्तते, तत्र पठितं वर्तते। अतः अस्य एतदुदाहरणद्वयस्य साधनाय महान् कालः अपेक्षितः इति नास्ति। तत्र कथयति व्याख्याता। पश्यन्तु। द्वयोः मात्रोः अपत्यम् इति विग्रहः। द्वयोः मात्रोः अपत्यम् इत्युच्यते। एवं किल। तत्र द्वि ओस् मातृ ओस् समासः तद्धितार्थोत्तरपदसमाहारे च इत्यनेन तद्धितार्थे सङ्ख्यात्वे तद्धितार्थे अयं समासः। ततः नाम द्विगुसमासः, सङ्ख्यापूर्वो द्विगुः नाम अत्र द्विगुसमासो वर्तते इत्यर्थः। ततः प्रातिपदिकसंज्ञा सुबुलुक् द्विमातृ इति लभ्यते। द्विमातृ इति प्रातिपदिकात् तत्र अण इति प्रत्ययः भवति अपत्यार्थे। द्विमातृ अण अणित्वात् आदिवृद्धिः। द्वैमातृ अण अपि च किं भवति, ऋकारस्योकारः नाम ऋकारस्य उदादेशोऽपि प्रवर्तते खलु। तत्र तपरकरणमस्ति, अतः ह्रस्वः एव उकारः भवति। एवं खलु। अतः मातृशब्दे यः ऋवर्णः तस्य स्थाने उकारः सचरपरः सन् प्रवर्तते। अतः का स्थितिः जायते, द्वैमात् उर् अ द्वैमातुर्र इति सिद्धं भवति। समीचीनं। स च अण यः प्रवर्तते नैव स च उदादेशः यः ऋकारस्य स्थाने प्रवर्तते स च उरण्डपरः इति परिभाषाबलात् रपरसन्नेव प्रवर्तते। अतः द्वैमातुर् द्वैमातुर्र प्रातिपदिकसंज्ञा सुप्रत्ययः सस्यविरुक्ते विसर्गे सति द्वैमातुरः इति भवति प्रयोगः सिद्धः। समीचीनम्। एवं षाण्मातुरः इति कथयति व्याख्याता। नाम षाण्मातुरः इत्यपि सिद्ध्यति। षण्णां मातॄणां अपत्यम् इत्यस्मिन् अर्थे तत्र अलौकिकविग्रहः षष् मातृ। ततः अपत्यार्थे अणप्रत्ययः आदिवृद्धिः सन्धिकार्यं। तत्र षकारस्य जष्त्वम् अनुनासिकत्वादिकं च विधाय णकारः लभ्यते। तत्सर्वं सन्धिप्रकरणे पठितमस्ति अस्माभिः। अतः षाण्मातृ अ
ऋकारस्य उदादेशः स च रपरसन् प्रवर्तते। षाण्मातुर् अ मेलनेन षाण्मातुर् इत्यस्मात् शब्दात् सुप्रत्ययः सस्य रुत्ते विसर्गे सति षाण्मातुरः इति भवति प्रयोगः सिद्धः इति तु संख्यापूर्वायाः मातुः अणप्रत्ययस्य उदाहरणम् अस्माभिः दृष्टम्। इदानीं तत्र सम् इति पठितः खलु, संख्या सम् इति। सम् इति प्रादिपूर्वकात् मातृशब्दात् अणः उदाहरणं द्रष्टव्यं। तदर्थम् उदाहरणं साधनीयम् अस्माभिः। सां मातुरः इति। तत्र समीचीना माता एवं किल, समीचीना माता सम्माता इत्युच्यते। नाम या माता समीचीना भवति, उत्तमा भवति, कुमाता न भवति, सा सम्माता इत्युच्यते। प्रातिसमासः वक्तुं शक्यते। अग्रे कथयति तस्याः इति तु न कथयति सम्मातुः अपत्यं सां मातुरः। तर्हि सम्मातुः अपत्यम् इत्यस्मिन् अर्थे सम्मातृ इत्यनेन शब्देन अण इति प्रत्ययः विधीयते। केन? तदेव मातृसङ्ख्यासम्भद्रपूर्वायाः इत्यनेन विधीयते वा इत्यपि चर्चा भविष्यति अग्रे। अतः अणि सति सम्मातृ अ आदिवृद्धिः, सामातृ अ ऋ वर्णस्य स्थाने उदादेशः स च रपरस्सन् सामातुर् अ सामातुर्र ततः सुप्रत्ययः सस्य रुत्वे विसर्गे सति सामातुरः इति प्रयोगः भवति सिद्धः। समीचीनम्। ततः अन्तिमः शब्दः पठितः सूत्रे भद्र इति शब्दः। भद्रपूर्वकात् मातृ इति शब्दादपि अण् भवति। तत्र कथयति अग्रे भद्रा चासौ माता च इति विग्रहः। एवं किल, भद्रमाता, भद्रा चासौ माता च भद्रमाता, भद्रमातृशब्दः भवति। तत्र भद्रा इत्यस्य पुंवदभावेन भद्र इति लभ्यते। तर्हि भद्रमातृ इत्यस्मात् शब्दात् अणप्रत्ययः अपत्यार्थे, भद्रमातुः अपत्यं पुमान् इत्यस्मिन् अर्थे अणप्रत्ययः भद्रमातृ अ। ततः अपत्यार्थे अणप्रत्ययः भद्रमातृ अ आदिवृद्धिः भाद्रमातृ अ। ततः आदिवृद्धौ सत्यां भाद्र मातृ अ पुनः उदादेशोऽपि भविष्यति खलु। मातृशब्दस्य ऋवर्णः यः वर्तते तस्य स्थाने उकारादेशः रपरस्सन् भाद्रमातुर् अ भाद्रमातुर सुप्रत्ययः सस्य वृत्ते विसर्गे सति भाद्रमातुरः इत्यपि प्रयोगः तत्र भवति सिद्धः। समीचीनम्। अग्रे उच्यते कश्चन विशिष्टः अत्र विचारः। किं कथयति, ननु तस्यापत्यम् इत्येव सिद्धे अणविधिर्व्यर्थ एव इत्यत आह। नाम अणविधिः यः वर्तते सः व्यर्थः एव अस्ति। कुतः? तस्यापत्यम् इत्यनेन अण् क्रियते एव खलु। अतः एतेन एव सूत्रार्थं पश्यन्तु किमुक्तं, संख्यादिपूर्वस्य मातृशब्दस्य उदादेशः स्यात् अण् प्रत्ययश्च खलु। अतः एतेन अण् न वक्तव्यः। अण् तु तस्यापत्यम् इत्यनेन एव सिद्धः। तर्हि किमर्थं सूत्रम् इति चेत् अग्रे उच्यते आदेशार्थं वचनमिति। नाम किमर्थम् इदं सूत्रमिति चेत् अग्रे उच्यते उदादेशस्य अणसंयोगेन विध्यर्थमित्यर्थः। नाम मातृशब्दस्य उदादेशः नाम ऋवर्णस्य स्थाने उदादेशः रपरस्सन् अणसंयोगेन सता एव तत्र भवतु इत्यर्थः। अणसंयोगेन एव सः उदादेशो भवतु इत्यर्थः।
केनचन अन्यप्रत्ययसंयोगेन अयमुदादेशो न भवतु इति उच्यते। अतः एतदर्थं वस्तुतः इदं सूत्रं, यद्यपि अणः विधानं तु तस्यापत्यम् इत्यनेन एव भवति इति अत्र कश्चन विशेषः उक्तः। एवं किल इति कश्चन विशेषः उक्तः। अन्यश्च कश्चन विशेषः अत्र उच्यमानः वर्तते। अतीव तत्र महत्त्वपूर्णः विशेषः, विलक्षणश्च विशेषः उच्यमानः वर्तते। अवधानेन श्रूयते चेत् निश्चयेन तस्य अवगमनं भवति। उपस्थाप्यते अवतरणिका कथयति, ननु धान्यं यो मिमीते तस्यापि मातुर्ग्रहणं कुतो न स्यात्। पश्यन्तु, मातृशब्दः यः ऋकारान्तः वर्तते, सः ऋकारान्तशब्दः नाम यः विचारः व्याख्यात्रा अथवा ग्रन्थकारेण अधुना आरब्धः वर्तते, तस्य विचारस्य इतोपि सरलतया अवगमनाय अत्र किञ्चिदुच्यते। मित्राणि, मातृशब्दः यः वर्तते ऋकारान्तः, सः मातृशब्दः स्त्रीलिङ्गे तु भवत्येव प्रसिद्धिः अस्ति, पुंलिङ्गे अपि भवति। एवं किल, तत्र मा इति धातोः त्रिजन्तः शब्दः, त्रिच् प्रत्ययं यदि कुर्मः तर्हि तत्र मातृ इति शब्दः भवति। एवं किल, मातृशब्दः यः जननीवाचकः, सः तु अव्युत्पन्नः शब्दः, स्वाभाव्येनैव ऋकारान्तः, स्त्रीलिङ्गे च वर्तते। तत्र तु माता, मातरौ, मातरः, मातरं, मातरौ, मातृः, एवं रीत्या रूपाणि भवन्ति। तत्र परिच्छेतृवाचकः यः शब्दः, माता अर्थात् मापनं यः करोति, परिमापनं यः करोति, सः माता, तस्य रूपाणि कथमिति चेत् माता, मातारौ, मातारः, मातारं, मातारौ, मातॄन्, इतः अग्रे कदाचित् रूपेषु अधिकः भेदः न स्यात्, तृतीयातः आरभ्य। भवतु नाम, तथापि मूलप्रकृतिस्तु समानैव खलु। स्त्रीलिङ्गे विद्यमानस्य मातृ इति शब्दस्य तत्र यत्स्वरूपं तदेव स्वरूपं पुंलिङ्गे विद्यमानस्य परिच्छेतृवाचकस्य मातृशब्दस्यापि वर्तते एव खलु। षष्ठ्याः एकवचने स्त्रीलिङ्गे विद्यमानस्य मातृशब्दस्यापि मातुः इत्येव प्रयोगः सिद्ध्यति। पुंलिङ्गे विद्यमाने तत्र मातृ इति परिच्छेतृवाचकस्यापि षष्ठीविभक्तेः मातुः इत्येव प्रयोगः खलु सिद्ध्यति। अतः मातुः उत् संख्यासम्बद्ध इत्यादि सूत्रे मातुः इत्युक्तं खलु। तेन मातुः इत्यनेन तत्र संख्यासम्भद्रपूर्वत्वं स्त्रीलिङ्गे विद्यमानस्य एव मातृशब्दस्य स्यात्, तद्भिन्नस्य पुंलिङ्गे विद्यमानस्य मातृशब्दस्य न स्यात् इत्यत्र किं विनिगमकम्, अथवा ततोपि स्यात्, नाम पुंलिङ्गे विद्यमानात् मातृशब्दादपि कीदृशात् संख्यासम्भद्रपूर्वकात् मातृशब्दादपि तत्र अण् अपि च तत्र उदादेशः स्यात् खलु, अथवा कुतो न स्यात् इति तदेव अत्र उच्यमानं वर्तते व्याख्यात्रा। एवं खलु, ननु धान्यं यो मिमीते अर्थात् तस्य मापनं करोति, परिच्छेदनं करोति, एतावदिदं धान्यं वर्तते इत्येवं रीत्या परिमापनं करोति यः, तस्य अपि मातुः ग्रहणं कुतो न स्यात्, नाम तादृशस्य मातुः अपि सूत्रे मातुः इति पदेन ग्रहणं कुतो न स्यात् इति शङ्क्यते। शास्त्रकाराणां शैली एषा। आदौ अवतरणिकां पूर्वपक्षं वा
उपस्थापयन्ति, ततः परं तस्य समाधानेन तत्र अवगमनम् अथवा बोधं कारयन्ति। एवं खलु? तत्र उच्यते तथा च तत्रापि द्वैमातुरादिकं प्राप्नोति इत्यतः। एवं यदि स्यात्, स्त्रीलिङ्गे पुंलिङ्गे विद्यमानात् मातृशब्दात् संख्यासम्बद्धपूर्वकादपि अणप्रत्ययः उदादेशः यदि स्यात्, तर्हि पुंलिङ्गे अपि द्वैमातुरादीनि रूपाणि सिद्धिं प्राप्नुयुः अथवा सिद्धेयुः इति। एवं किल? इत्यतः आह तथा न भवति। अतः तस्य समाधानाय कथयति, सिद्धान्ततया समाधानं कथयति। किं? स्त्रीलिङ्गनिर्देशः अर्थापेक्षः इति। मूले पश्यन्तु, मूले किमुक्तं? स्त्रीलिङ्गनिर्देशः अर्थापेक्षः इति। नाम अग्रे कथयति, मातृगतं स्त्रीत्वं शब्दे आरोप्य, एवं खलु, संख्यासम्भद्रपूर्वायाः इति निर्दिश्यते इति। एवं खलु? संख्यासम्भद्रपूर्वायाः इति खलु उक्तं? संख्यायाः सम्भद्रपूर्वायाः इति वक्तव्यस्य अपेक्षा का? मातुः संख्यासम्भद्रपूर्वस्य इत्यपि खलु वक्तुं शक्नोति। विशिष्य स्त्रीलिङ्गे एव सम्भद्रपूर्वायाः इति कुतः उक्तं? पश्यन्तु, सूक्ष्मेक्षिकां पश्यन्तु सूत्रकारस्य। अत्यन्तं विलक्षणा सूक्ष्मेक्षिका, लाघवेन महान्तमपि विषयं कथयितुम्। एवं किल? अतः स्त्रीलिङ्गनिर्देशः अर्थापेक्षः इत्यस्य अयम् अभिप्रायः। नाम मातृगतं स्त्रीत्वं शब्दे आरोप्य, नाम तत् मातृगतं यत् स्त्रीत्वं वर्तते तत् कस्मिंश्चित् शब्दविशेषे समारोप्य स च शब्दः कः? संख्यासम्भद्रपूर्वा इति। अतः तत्र स्त्रीलिङ्गत्वेन तस्य, नाम मातुः इत्यस्य यद् विशेषणं प्रदत्तम्, इतोपि सरलतया अत्रत्यः सिद्धान्तः अवगन्तव्यश्चेत्, मातुः इत्यस्य विशेषणत्वेन प्रयुक्तः यः शब्दः, सः विशेषणशब्दः स्त्रीलिङ्गे प्रयुक्तः। कुतः प्रयुक्तः? येन प्रकृते संख्यासम्भद्रपूर्वकः मातृशब्दः केवलः स्त्रीलिङ्गस्थः एव गृहीतः स्यात् इति एतदर्थम्। एवं खलु? अग्रे कथयति, अतः स्त्रीलिङ्गस्य मातृशब्दस्य जननीवाचकस्य ग्रहणम् इत्यर्थः। अतः प्रकृते स्त्रीलिङ्गे विद्यमानस्य एव मातृशब्दस्य ग्रहणम् अत्र भवति। तत्र नाम मूले उक्तं खलु, स्त्रीलिङ्गनिर्देशः अर्थापेक्षः। नाम स्त्रीलिङ्गनिर्देशः तु अत्र नाम अर्थस्य अपेक्षां करोति। नाम स्त्रीलिङ्गार्थः एव अत्र विवक्षितः वर्तते। एतदर्थं तत्र विशेषणत्वेन स्त्रीलिङ्गं प्रयुक्तम् इत्यर्थः। तेन धान्यमातुर्नेति इति उपरि उक्तं खलु। मूले पश्यन्तु, तेन धान्यमातुर्न कथयति। अत्र मातृशब्दस्य क्व धान्यमातुः इत्यत्र धान्यमाता इत्यत्र धान्यमातृशब्दस्य परिच्छेत्रिवाचिनः, नाम परिच्छेत्रिवाचकः सः वर्तते, परिमापकः कश्चन वर्तते। परिच्छेत्रिवाचिनः पुंलिङ्गत्वादिति भावः, नाम तस्य पुंलिङ्गत्वं भवति। अतः पुंलिङ्गत्वे सति तादृशधान्यादीनां माता यः भवति, तन्मातृशब्दान्तात् सम्भद्रपूर्वकात् अणप्रत्ययः तत्सन्नियोगः उदादेशश्च मातृशब्दस्य न भवति इत्यर्थः। एवं खलु? तर्हि ततः तु सामान्येन अण विधातुं शक्नुमः, परन्तु उदादेशो न भविष्यति। तर्हि अण यदि कर्तव्यः तर्हि चिन्तयन्तु, तत्रापि विग्रहः एवं कर्तुं शक्यते खलु। द्वयोः मात्रोः अपत्यम्, एवं खलु। तर्हि तत्र मातृशब्दः पुल्लिङ्गे विद्यमानः अस्ति इति चिन्तयन्तु। तर्हि तस्मात् केवलः अणेव भविष्यति, एवं किल? उदादेशो न भविष्यति। अण तु भवितुम् अर्हति, तत्र क्लेशो नास्ति। अतः
द्वैमातृ अ, ऋ वर्णस्य स्थाने यणवर्णः र, द्वैमातृ अ, द्वैमात्र। तर्हि द्वयोः मात्रोः अपत्यं द्वैमात्रः इति, न तु द्वैमातुरः। अयं भेदः अत्र बुद्धौ स्थापनीयः। नाम केवलात् स्त्रीलिङ्गे विद्यमानात् मातृशब्दादेव सम्बद्धपूर्वकात् अणसन्नियोगः उदादेशः। पुंलिङ्गे विद्यमानात् मातृशब्दात् तु अणेव न तु उदादेशः इत्यर्थः। एवं किल? भवतु, अग्रे उच्यते। प्रत्युदाहरणचर्चा अग्रे क्रियमाणा वर्तते। तां प्रत्युदाहरणचर्चाम् अयि मित्राणि वयम् अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठे तावत् एतावन्तमेव विषयं पठित्वा इहैव उपसंहरामः। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च अपत्याधिकारप्रकरणस्य 12 एषः पाठः समाप्तिं गतः।